सुखार्थं धनम् आवश्यकं, धर्मार्थम् अधर्मार्थं धनं न आवश्यकम् इति शिक्षेति। एषः अस्माकं श्लोकः। धर्मात् ततः सुखम्। अर्थात् जीवनस्य सुखमयं जीवनं निमित्तं किम् आवश्यकं? धर्म, ततः पूर्वं धर्मस्य आधारः धनं, धनस्य आधारः योग्यता, योग्यतायाः आधारः विनम्रता, विनम्रतायाः आधारः प्रथमः आधारः विद्या। अर्थात् भवतां बाल्यकाले एषः कालः महत्वपूर्णः कालः। अतः सम्पूर्ण समयं 100% अवधानं करणीयं। कुत्र? विद्यायां। विद्यार्जनार्थं सर्वविधं प्रयत्नः करणीयः, सर्वविधः उद्योगः करणीयः।